अथ श्रीशिवानन्दलहरी स्तोत्रम् ध्यानम्। ऐङ्कारा ह्रीङ्कारा रहस्ययुक्त श्रीङ्कारा गूढार्थमहाविभूत्या ओङ्कारमर्म प्रतिपादिनीभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपः फलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोकत्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियम् गलन्ती शम्भो त्वच्चरितसरितः किल्बिषरजः दलन्ती धीकुल्या सरणिषु पतन्ती विजयताम् दिशन्ती संसारभ्रमण परिताप उपशमनं वसन्ती मच्चेतो हृदभुवि शिवानन्दलहरी। त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं चलदुरगहारं मृगधरं महादेवं देवं मयि सदयभावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे। सहस्रं वर्तन्ते जगति विबुधाः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुसरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनम्। स्मृतौ शास्त्रे वैद्ये शकुनकविता गानफणितौ पुराणे मन्त्रे वा स्तुतिनटन हास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं वा सर्वज्ञ प्रथितकृपया पालय विभो। घटो वा मृत्पिण्डोऽपि अनुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजः शम्भोः भजम परमसौख्यं व्रजसुधीः। मनस्ते पादाब्जे निवसतु वचस्तोत्रफणितौ करौ चाभ्यर्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिः नयनयुगलं मूर्तिविभवं परग्रन्थान्कैर्वा परमशिवजाने परमतः यथा बुद्धिशुक्तौ रजतमिति काचाश्मणिमणिः जले पैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवदन्यं जडजनः महादेवेशं त्वां मनसि च नमत्वा पशुपते। गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्प्यैकं चेतः सरसिजम् उमानाथ भवते सुखेनावस्थातुं जनैः न जानाति किमहः नरत्वं देवत्वं न गवनमृगत्वं मशकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं
सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारसक्तं चेत् हृदयमिह किं तेन वपुषा वटुर्वा गेही वा गतिरपि जटी वा तदितरः नरो वा यः कश्चित् भवतु भव किन्तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारञ्च वहसि गुहायां गेहे वा बहिरपि वने वाद्रिशिखरे जले वा वह्नौ वा वसतु वसतेः किं वद फलम् सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्धं परमकृपया पातुमुचितं मदन्यः को दीनः तव कृपण रक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषामपि किमुत बन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकलाः प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किन्न हरसि भवध्यानविमुखां दुराशा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रन् न खलु सुवृतं पशुपते कथं वा निर्यत्नं कर्णकमुखे नैव लुलितम् विरिञ्चिर्दीर्घायुर्भवतु भवता तत्परशिरः चतुष्कं संरक्ष्यं स खलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीना वनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलम् कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पाणां श्रेणिः निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदाशा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशा दुराशा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किन्न व्यपनयसि कस्योपकृतये वदेयं प्रीतिश्चेत् तव शिवकृतार्थां खलु वयम् सदा मोहाटव्यां चरति युवतीनां कुचगिरौ नटत्याशा शाखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो धृतिस्तम्भाधारां
दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्चेत् स्फुटपटकटीं प्राप्य विशदां जयस्वामिन् शक्त्या सह शिवगणैः सेवितविभो। प्रलोभाद्यैरर्थाहरणपरतन्त्रो धनिगृहे प्रवेशोद्युक्तः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम्। करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्याः फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वा तत्खेदं कथमिह सहे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्बस्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः। स्तवैर्ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केलिभिः मदकलमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिनयनम् उमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुम्। कदा वा त्वां दृष्ट्वा गिरिश तव भव्याङ्घ्रियुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यैः मुदमनुभविष्यामि हृदये। करस्थे हेमाद्रौ गिरिशनिकटस्थे धनपतौ गृहस्थे स्वर्भुजाम् अमरसुरभिचिन्तामणिगणे शिरस्थे शीतांशौ चरणयुगलस्थे किल शुभे कमर्थं धास्योऽहं भवतु भवदर्थं मम मनः। सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्तिर्धुर्यजनता साङ्गत्यसम्भाषणे सालोक्यञ्च चराचरात्मकतनो ध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम्। त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो। वीक्षां मे दिश चाक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु। वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बर्हिमुखाध्यक्षता पात्रे काञ्चनगर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो। नालं वा परमोपकारकमिदं त्वेकं पशूनां पते
पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौषधमति ज्वालाकरं भीकरं निक्षिप्तं गरलङ्गलेन गिलितं नोद्गीर्णमेव त्वया ज्वालोघ्रः सकलामराधिभयदः श्वेलः कथं वा त्वया दृष्टः किञ्च करे धृतः करतले किं पक्वजम्बूफलं जिह्वायां निहितश्च सिद्धिगुटिका वा कण्ठत्तेषे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्मन् वद नालं वा सकृदेव देव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमपि आलोकनं मादृशां स्वामिन्नस्थिरदेवतानुसरणायासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवत् धैर्यं चेदृशमात्मनः स्थितिरियं चान्यैः कथं लभ्यते भ्रश्यद्देवगणं त्रसन्मुनिगणं नश्यत्प्रपञ्चं लयं पश्यन्निर्भय एक एव विहरति आनन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकल श्रेयःप्रदोद्योगिनः दृष्टादृष्टमतोपदेशकृतिनः बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमान्तरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मनः कुम्भे साम्भतवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलं सत्वं मन्त्रमुदीरयन् निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां बुद्धिमादरेण सुमनः सङ्घासमुद्यन्मनः मन्थानं दृढभक्तिरजुःसहितं कृत्वा मथित्वा ततः सोमङ्कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्नः शिवा सोमः सद्गुणसेवितो मृगधरः पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विनाशं गतं कामक्रोधमदादयो विगलिताः कालासुखाविष्कृताः ज्ञानानन्दमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचोघटेन कविता कुल्योपकुल्याक्रमैः आनीतैश्च सदाशिवस्य चरिताम्भोराशि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमाः साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कृतः पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जय
स्तोत्रध्याननति प्रदक्षिण सपर्यालोकानकर्णने जिह्वाया चित्तशिरोङ्घ्रिहस्तनयन श्रोत्रैरहं प्रार्थितः मामाज्ञापय तन्निरूपय मुहुः मामेव चः गाम्भीर्यं परिखापदं घनधृतिः प्राकार उद्यद्गुणः तोमश्चाप्तबलं घनेन्द्रियचयः द्वाराणि देहे स्थितः विद्यावस्तुसमृद्धिः अति अखिलसामग्री समेते सदा दुर्गार्ति प्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छत्वम् इतस्ततो गिरिशभो मय्येव वासं कुरु स्वामिन्नादिकिरातमामकमनः कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मदजुषः मात्सर्यमोहादयः तान् हत्वा मृगया विनोदरुचिता लाभञ्च सम्प्राप्स्यसि करलग्नमृगः करीन्द्रभङ्गः घनशार्दूलविखण्डनोस्तजन्तुः गिरिशो विशदाकृतिश्च चेतः कुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दश्शाकिशिकान्वितैः द्विजवरैः संसेविते शाश्वते सौख्यापादिनिखेदभेदिनी सुधासारैः फलैर्दीपिते चेतः पक्षिशिकामणे त्यज वृथा सञ्चारमन्यैरलं नित्यं शङ्करपादपद्मयुगली नीढे विहारं कुरु आकीर्णे नखराजकान्तिविभवैः उद्यत्सुधा वैभवैः आधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंस गिरिजानाथाङ्घ्रिसौधान्तरे शम्भुध्यानवसन्तसङ्गिनिहृत् आरामेघजीर्णच्चदाः स्रस्ता भक्तिलता छटा विलसिताः पुण्यप्रवालश्रिताः दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासना ज्ञानानन्दसुधामरन्दलहरी संवेत्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत् सद्वासनाविष्कृतं शम्भुध्यानसरोवरं व्रजमनो हंसावतंसस्थिरं किं क्षुद्राश्रयपल्वलभ्रमण सञ्जाताश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदां भोजालवालोद्यता स्थैर्योपघ्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता उच्चैर्मानसकायमानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्मसंवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेमभ्रमराभिराममसकृत् सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमनः पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुन महालिङ्गं शिवालिङ्गितम् बृंहीच्छान्नटनोत्कटः करीमद ग्राही स्फुरन्माधव आह्लादो नादयुतो महासितवपुः पञ्चेषुणा चादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनः राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं
घनविपद्ग्रीष्मच्छिदा कर्मठं विद्यासस्य फलोदयाय सुमनः संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलं शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशेन शिखी समस्तफणिनां नेत्रा कलापीनत अनुग्राही प्रणवोपदेशनिनदैः केकीतीयो गीयते श्यामां शैलसमुद्भवां घनरुचिं दृष्ट्वा नटन्तं मुदा वेदान्तोपवने विहाररसिकं तन्नीलकण्ठं भजे सन्ध्याघर्मदिनात्ययः हरिकराघातप्रभूतानक ध्वानो वारिदगर्जितं दिविशदां दृष्टिच्छटा चञ्चला भक्तानां परितोषबाष्पविततिः वृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तन्नीलकण्ठं भजे आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगतः संरक्षणोद्योगिने ध्येयायाखिलयोगिभिः सुरगणैः ज्ञेयाय मायाविने सम्यक्ताण्डवसम्भ्रमाय जटिने सेयं नतिः शम्भवे नित्याय त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमनः प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकल आम्नायान्तसञ्चारिणे सायन्ताण्डवसम्भ्रमाय जटिने सेयन्नतिः शम्भवे नित्यं सोदरपोषणाय सकलान् उद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवतः सेवान्न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः त्वं सर्वसर्वान्तरः तिष्ठस्येव हि तेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवः क्षितिनभो व्याप्तं तमो मण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यः खिन्न भवस्य हो घनतरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षात् प्रसन्नो भव हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोधस्थोयहृतश्रमेण पथिकः छायान्तरो वृष्टितः भीतस्वस्थगृहं गृहस्थमतिथिः दीनः प्रभुं धार्मिकं दीपं सन्तमसाकुलश्च शिखिनं शीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भोः पदाम्भोरुहम् अंकोलं निजबीजसन्ततिरयस्तान्तोपलं सूचिका साध्वीनैज विभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभं प्राप्नोतीह यथा तथा पशुपतेः पादारविन्दद्वयं चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दाश्रुभिरातनोति पुलकं नैर्मल्यतश्चाधनं वाचा शङ्खमुखे स्थितैश्च जठरा
पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषः रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति। मार्गावर्तितपादुका पशुपतेः अङ्गस्य कूर्चायते गण्डूशाम्बुनिषेचनं पुररिपोः दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते भक्तिः किन्न करोत्यहो वनचरः भक्तावतंसायते। वक्षस्ताडनमन्तकस्य कठिन अपस्मारसम्मर्दनं भूभृत्पर्यटनं नमः सुरशिरः कोटीरसंहर्षणं कर्मेदं मृदुलस्य तावकपद द्वन्द्वस्य गौरीपते मच्चेतो मणिपादुकाभिहरणं शम्भो सदाङ्गीकुरु। वक्षस्ताडनशङ्कया विचलितः वैवस्वतो निर्जराः कोटीरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृताश्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम्। क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितं तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया। बहुविधपरितोषबाष्पपूर स्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदघोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकाम्। जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देव अस्ति यदि राजमौले भवदाभरणस्य नास्मि किं पात्रम्। अर्हसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे जगदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरणबाणगणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रः सानन्दमावहति सुस्थिरराजलक्ष्मीम्। ध्यानाञ्जनेन समवेक्ष्य तमः प्रदेशं भित्त्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ते ये पादपद्ममिहते शिवते कृतार्थाः भूदारतामुदवहद्यदुपेक्षया श्रीभूदार एव किमतः सुमते लभस्व केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य। आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैः दिव्यगन्धैरमन्दैः आशाशाटीकस्य पादारविन्दं चेतः पेटीं वासितां मे तनोतु। कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढ। भक्तिर्महेशपदपुष्करमावसन्ती
कादम्बिनीव कुरुते परितोषवर्षं सम्पूरितो भवति यस्य मनस्तटाकः तज्जन्म सस्यमखिलं सफलं च नान्यत् बुद्धिस्थिरा भवितुमीश्वरपादपद्म सक्ता वधूर्विरहिणीव सदा स्मरन्ति सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितेव शिवमन्त्रजपेन वन्ते सदुपचारविधिषु अनुबोधितां सविनयां सुहृदं सदुपाश्रितां मम समुद्धर बुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगिमनः सरोजदल सञ्चारक्षमस्त्वत्क्रमः शम्भो तेन कथं कठोरयमराड् वक्षः कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हा मे मनश्चिन्तयति एतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये येष्यत्येष जनिं मनोस्य कठिनं तस्मिन्नटानीतिं द्रक्ष्यायै गिरिसीम्नि कोमलपद न्यासः पुराभ्यासितः नो चेद् दिव्यगृहान्तरेषु सुमनस्तल्पेषु वेद्यादिषु प्रायः सत्सु शिलातलेषु नटनं शम्भो किमर्थं तव कञ्चित् कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चित् ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चित् दशामीदृशीं यः प्राप्नोति मुदा त्वदर्पितमना जीवन् स मुक्तः खलु बाणत्वं वृषभत्वम् अर्थवपुषा भार्या त्वमार्यापते होणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ त्वत्पादेनैनार्पणं च कृतवान् त्वद्देहभागो हरिः पूज्यात् पूज्यतरः स एव हि न चेत् को वा तदन्योऽधिकः जननमृतियुतानां सेवया देवतानां न भवति सुखलेशः संशयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते य इह परमसौख्यं ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदयगेहे सर्वदा संवसत्वम् जलधिमथनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धः प्रवीणः अशनकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहन्ते कल्पयानीन्दुमौले पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वन्न च वाकिटीत्वमपि न प्राप्तं मया दुर्लभं जाने मस्तकमङ्घ्रिपल्लवम् उमा जानेन तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा अशनं गरलं फणीकलापः वसनं चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि यदा कृताम्भोनिधिसेतुबन्धनः करस्थलाधकृतपर्वताधिपः भवानी ते लङ्घितपद्मसम्भवः तदा शिवाचास्तव भावनक्षमः
नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यानसमाधिभिर्न तिष्ठः धनुषा मुसलेन चाश्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भोः अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावे मुक्ते भाजनं राजमौले दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदुरहङ्कृतिर्दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरीशं मामिह समुद्धर सत्कटाक्षैः सोमकलाधरमौलौ कोमलघ्नकन्धरे महामहसि स्वामिनी गिरिजानाथे मामकहृदयं निरन्तरं रमताम् सारसना तेन यने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गं वदति क्षेते सदार्चतः स्मरति अतिमृदुलौ मम चरणौ अतिकठिनन्ते मनो भवानीश इति विचिकित्सां सन्त्यज शिव कथमासीत् गिरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालानि हृदयमदेभं भदानचिद्यन्त्रैः प्रचरत्यभितः प्रगल्भवृत्त्या मदवानीश मनःकरीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्थानुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण इदन्ते युक्तं वा परमशिवकारुण्यजलधे कतौ तिर्यग्रूपं तव पदशिरो दर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि नमृषा देवा विरिञ्चादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे धानातुषस्तोमवत् भूतास्त्वां विदुरत्तमोत्तमफलं शम्भो भवत्सेवकाः इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीमच्छङ्कराचार्यविरचित श्रीशिवानन्दलहरी स्तोत्रं सम्पूर्णम्।